प्रस्वानासोरथा इवाहार्मन्दो नश्रवस्य वा सोमासोरायेः अक्रमु हिन्वानासोरथा इवदधन्विरेगभस्त्यो भरासः कारिणामिवाः राजानो न प्रशस्तिभिः सोमासो गोभिरञ्जतेः यज्ञो न सप्तधातृभिः परिसुवानास इन्दवो मदाय बर्हणा गिराः सुताः अर्षन्ति धारयः आपानासो विवस्वतो जनन्द पुषसो भगम् सूरा अण्वम्भितन्वतेः अपद्वारामतीनां प्रत्नाः ऋण्वन्ति कारवा वृष्णो हरस आयवा समीचीना स आसते होतारः सप्तजामयाः पदमेकस्य पिप्रतः नाभानाभिन्न आददे चक्षुश्चि सूर्ये स च कवेरपत्यमादुहेः अभिप्रिया दिवस्पदमध्वर्युभिर्गुहाहितम् सूर्यः पश्यति चक्षसः